नमस्सर्वेभ्यः। विलम्बार्थं क्षन्तव्याहम्। अद्य परमलघुमञ्जूषायाः नवमः पाठः, मार्च् मासस्य 22 दिनाङ्कः। लक्षणाबीजं लक्षणानिराकरणं च अद्य पठामः। आदौ मङ्गलम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। शिवं नत्वा हि नागेशेनानिन्द्या परमालघुः वैयाकरणसिद्धान्तमञ्जूषैषा विरच्यते। परमलघुमञ्जूषायां लक्षणनिरूपणम् अधीयमानमस्ति। स्वशक्य संबंधो लक्षणा इति लक्षणायाः लक्षणं। स्वं नाम पदं तस्य यः शक्यार्थः तेन सह संबंधः लक्षणा पदेन अभिधीयते। सा च लक्षणा द्विविधा, गौणी शुद्धा चेति। यत्र सादृश्य संबंधः भवति शक्यार्थस्य लक्ष्यार्थस्य च सा लक्षणा गौणी इत्युच्यते। सादृश्यम् अतिरिच्य अन्यः कोऽपि सम्बन्धश्चेत् शुद्धा लक्षणा इत्युच्यते। यथा अग्निर्माणवकः इत्यत्र माणवकः अग्निः इत्यत्र अग्निशब्दस्य शक्यार्थः वह्निः, किन्तु तत्सदृशः माणवकः इति अग्निसदृशे लक्षणा क्रियते। तत्र सादृश्यसम्बन्धेन लक्षणा सादृश्यसम्बन्धः भवति। गङ्गायां घोषः इत्यत्र तु गङ्गापदस्य शक्यार्थः प्रवाहः, लक्ष्यार्थस्तु तीरं। तत्र सामीप्यसम्बन्धः अथवा संयोगसम्बन्धः न तु सादृश्यसम्बन्धः, अतः सा शुद्धा लक्षणा इत्युच्यते। पुनश्च लक्षणा द्विविधा भवति, अजहत्स्वार्था जहत्स्वार्था इति। स्वार्थ संवलित परार्थाभिधायिका अजहत्स्वार्था लक्षणा, अर्थात् शक्यः अर्थः कश्चित् भवति, तेन सह अन्यस्यापि अधिकस्य कस्यचित् अर्थस्य प्रतीतिः भवति चेत् सा अजहत् स्वार्था। जहाति नाम त्यजति इत्यर्थः। स्वार्थं न जहाति, स्वार्थः शक्यार्थः अपि भवति, तेन सह अधिकः कश्चिदर्थः प्रतीयते इत्यर्थः। यथा काकेभ्यो दधिरक्ष्यताम् इत्युक्ते न केवलं काकेभ्यः अपि तु उपघातकेभ्यः सर्वेभ्यः, ये प्राणिनः शुनको वा बिडालो वा अन्यः कश्चिद्वा दधि नाशयितुं प्रयतेत तस्य सर्वस्यापि निवारणं करणीयम् इत्यर्थः विवक्षितः। अतः तत्र काकपदस्य शक्यार्थः काकपदार्थः अपि अस्ति, तेन सह अन्येषां पदार्थानामपि परिगणनं क्रियते इत्यतः अत्र अजहत्स्वार्था लक्षणा। यत्र तु सर्वथा स्वार्थस्य प्रतीतिः न भवति, केवलस्य लक्ष्यार्थस्य स्वार्थविरहितस्य परार्थस्य अभिधानं भवति, सा जहत्स्वार्था लक्षणा इत्युच्यते। स्वार्थं जहति नाम त्यजति इत्यर्थः। यथा मञ्चाः क्रोशन्ति इत्यस्ति। क्रोशन्ति नाम क्रन्दन्ति, आक्रन्दनं कुर्वन्ति इति। तत्र मञ्चानां क्रोशनसामर्थ्यं नास्ति। अतः तत्र मञ्च शब्देन मञ्चस्थाः पुरुषाः स्वीक्रियन्ते। तत्र मञ्चरूपः शक्यार्थः त्यज्यते, तत् स्थिताः पुरुषाः इति अन्यः अर्थः एव स्वीक्रियते। मञ्चस्य क्रोशनं तु नास्त्येव. So it is different from the previous. In kakebhyo dadhirakshatam, kaka is also included in the the lakshana, and also other things which could destroy the curds. Kintu atra manchasya kroshanatvam nasti, atah manchasthitaah purushaah iti jahatsvartha iyam lakshana. अग्रे अद्यतनपाठे पश्यामः। जहदजहत् स्वार्थ इत्यस्ति। जहदजहल् लक्षण इत्युक्ते स्वार्थस्य कश्चन भागः त्यज्यते, कश्चन भागः स्वीक्रियते इति। यथा ग्रामो दग्धः इत्युच्यते। ग्रामः दग्धः इत्युक्ते ग्रामस्य पूर्णः भागः दग्धः इत्यर्थः न,
तत्र कश्चित् भागः ग्रामस्य एकदेशः दग्धः इति एकदेशे लक्षण तत्र पूर्णः ग्रामः न भाति लक्षणे किन्तु कश्चित् भागः so it is like the reverse of the ajahat swartha. So in ajahat swartha we add to the meaning, right? The meaning is expanded, whereas in jahat ajahat swartha the meaning is contracted. That is not the grama means the entire village किन्तु अत्र ग्रामस्य कश्चित् भागः एकदेशः एव विवक्षितः इति तदद्य अग्रे पश्यामः. तात्स्थ्यादिनिमित्तिका लक्षणा इत्यपि दृष्टं. लक्षणा पञ्चभिः निमित्तैः ज्ञायते इति वयं दृष्टवन्तः. तात्स्थ्यात् तथैव ताद्धर्म्यात् तत्सामीप्यात् तथैव च तत्साहचर्यात् तादर्थ्यात् ज्ञेया वै लक्षणा बुधैः इत्युच्यते. तात्स्थ्यं ताद्धर्म्यं तत्सामीप्यं तत्साहचर्यं तादर्थ्यं. So these are the 5 things which help us in deriving the lakshyartha. तात्स्थ्याद् यथा मञ्चाः क्रोशन्ति तत्र मञ्चस्थिताः इति तत् इत्यनेन शक्यार्थः स्वीक्रियते. तत्स्थः शक्यार्थे यत्तिष्ठति नाम ये जनाः तिष्ठन्ति ते लक्ष्यार्थत्वेन विवक्षिताः. अतः अत्र तात्स्थ्यनिमित्तिका लक्षणा. So ताद्धर्म्य is the sadrishya where the dharma shakyarthasya ye dharmaah te aropyante. अतः ताद्धर्म्यम् अग्निर्माणवकः इत्यादि. तत् सामीप्यं शक्यार्थस्य समीपे यः अस्ति सः लक्ष्यार्थत्वेन स्वीक्रियते. यथा गङ्गायां घोषः शक्यार्थः प्रवाहः तत् समीपे स्थितस्य तीरस्य लक्ष्यार्थत्वेन ग्रहणं भवति. तत् साहचर्यं शक्यार्थ सहचरितस्य लक्ष्यार्थस्य भानं भवति. यथा कुन्तान् प्रवेशय कुन्ताः कुन्तः नाम अस्त्रविशेषः तत् सहचरितः पुरुषः विवक्ष्यते. कुन्तान् प्रवेशय इत्युक्ते ये कुन्तान् धरन्ति अथवा गृह्णन्ति तादृशाः पुरुषाः विवक्षिताः. अतः कुन्त पदार्थस्य साहचर्येण अत्र लक्ष्यार्थस्य प्रतीतिः. ये कुन्तैः सहचरिताः भवन्ति तेषां ग्रहणं. तादर्थ्यात् कदाचित् शक्यार्थः यस्य कृते अस्ति सः लक्ष्यार्थः इति स्वीक्रियते. यथा इन्द्रः स्थूणा. स्थूणा नाम यूपं कश्चित् स्तम्भविशेषः. इन्द्रार्थः स्थूणा इन्द्रस्य कृते इति या स्थूणा निर्मीयते सा स्थूणा अपि इन्द्रः इत्येव उच्यते. तत्र शक्यार्थस्य तादर्थ्यम् अस्ति. तादर्थ्यसम्बन्धेन लक्ष्यार्थस्य भानं भवति इत्येवं पञ्चभिः निमित्तैः लक्षणायाः भानं भवति इति गतवर्गे दृष्टम्. Any doubts or questions regarding this? अग्रे पश्यामः. अन्वयादि अनुपपत्ति प्रतिसन्धानञ्च लक्षणा बीजम्. किन्निमित्तं लक्षणा स्वीक्रियते? शक्यार्थम् अतीत्य लक्ष्यार्थं प्रति किमर्थं गच्छामः? So what is the reason for which we have to we cannot stop at lakshyartha. We have to resort to a different meaning rather than the actual meaning of the word. किमर्थम् इति चेत् अन्वय अनुपपत्ति प्रतिसन्धानम्. अन्वये अनुपपत्तिः. यथाश्रुतस्य अन्वये काचित् अनुपपत्तिः. अनुपपत्ति is something which is not fitting. Okay? So if we directly take the direct meanings of the words, so you cannot relate them properly. अतः अस्माभिः शक्यार्थम् अतीत्य लक्ष्यार्थः स्वीक्रियते. यथा गङ्गायां घोषः. गतपर्याये अपि पठितं व्याख्यानम् इति चिन्तयामि. सो गङ्गायाम् इति अधिकरणम् अस्ति. गङ्गा अधिकरणं नाम प्रवाहः अधिकरणं. तत्र आधेयं किं? घोषः नाम ग्रामः. कथम् अन्वयः? हाउ कैन यू ग्राम कैन नॉट बी सिचुएटेड इन द गंगा प्रवाह. कथम् अन्वयः इति चेत् तदा अस्तु तर्हि गङ्गापदेन गङ्गाप्रवाहः इत्यर्थः न स्वीक्रियते. तत् सम्बन्धः नाम सामीप्यसम्बन्धेन तत्र तीरं स्वीक्रियते.
अधुना किं भवति गंगा शब्देन तीरं तीरम् अधिकरणं तत्र आधेयत्वेन घोषस्य संभवः अस्ति अतः उपपद्यते सो द कंस्ट्रक्शन विल फिट once we take the लक्ष्यार्थ तदेव लक्षणायाः बीजं नाम हेतुः अथवा कारणम् इत्युच्यते वस्तुतस्तु तात्पर्य अनुपपत्ति प्रतिसन्धानमेव तद्बीजम् वदति तात्पर्यं किं तात्पर्यं नाम वक्त्रा किं बोधयितुम् इष्यते तदेव तात्पर्यं तात्पर्यस्य अग्रे पुनः प्रकरणमस्ति तात्पर्यं नाम किम् इति सः कथयति सो तात्पर्य इज बेसिकली द इंटेंट न केवलम् अन्वयः केवलम् अर्थः परस्परम् अर्थः न संगच्छते अथवा अन्वयः न भवति इति कारणेनैव लक्षणा इति वक्तुं न शक्यते वस्तुतः तत्र तात्पर्यं किम् इति इत्यस्यैव प्राधान्यं तात्पर्य अनुपपत्तिः तात्पर्य अनुपपत्ति प्रतिसन्धानमेव तद्बीजम् अन्यथा एवं न स्वीक्रियते चेत् गंगायां घोषः इत्यादौ घोषादिपदे एव मकरादि लक्षणापत्तिः सो इफ resolving the problem with अन्वय is the intent of लक्षणा तदा किं भवति गंगायां घोषः इत्यत्र अस्माभिः किं स्वीक्रियते गंगापदस्य गंगातीरे लक्षणा गंगातीरे घोषः सम्भवति इत्यतः गंगातीरे ग्रामः इत्यर्थः संगच्छते इति उच्यते यदि तु अन्वय अनुपपत्तिः परिहरणीया so you have to resolve the mismatch between the two words अन्यथा अपि शक्यते सः वदति गंगायां घोषः इत्यादौ घोषादिपदे एव मकरादि लक्षणापत्तिः अस्तु गंगायां घोषः न संभवति अस्तु तर्हि घोषः इत्यत्र लक्षणां स्वीकुर्मः घोषशब्देन लक्षणा तत्र मकरादि प्रतीतिः मकरः एव भवेदिति न सो वी नीड समथिंग तात्स्थ्य तादर्थ्य तन्निमित्त सी मकरादि लक्षणापत्तिः घोषशब्दे लक्षणा then we can say we can derive a different meaning for the ghosha and say ghosha means makara or meena or something which is not naturally in the river तथा उक्ते अपि अन्वयानुपपत्ति परिहारः भवति किन्तु तात्पर्यं तत् न so that is not the तात्पर्य in the statement गंगायां घोषः अन्यथा गंगायां घोषः इत्यादौ घोषादिपदे एव मकरादि लक्षणापत्तिः तावता अपि अन्वय अनुपपत्ति प्रति परिहारात् घोषपदस्य यदि मकरे लक्षणा इति स्वीक्रियते अन्वयः तु उपपद्यते गंगा प्रवाहे मकरः अस्ति अन्वयः उपपद्यते किन्तु तत् न विवक्षितं तत्र तात्पर्यं नास्ति कथनस्य किं तात्पर्यं कश्चित् ग्रामः गंगायाः अत्यन्तं निकटे अस्ति तेन तद्गत शैत्यपावनत्वादि प्रतीतिः ग्रामे अपि भवतु इत्येव तात्पर्यम् अतः घोषपदे यदि लक्षणा स्वीक्रियते तेन अन्वय अनुपपत्ति परिहारः भवेत् तात्पर्य अनुपपत्तिस्तु तथैव तिष्ठति अतः लक्षणा बीजम् अन्वयानुपपत्तिः न अपि तु तात्पर्य अनुपपत्तिः गंगायां पापी गच्छति इत्यादौ गंगापदस्य नरके लक्षणापत्तेश्च अन्यः प्रयोगः अस्ति गंगायां पापी गच्छति इति प्रयोगः सो कश्चित् पापी गंगा प्रवाहे गच्छति कथमिदम् इति अत्रापि अनुपपत्तिः अस्ति किमर्थं यदि गंगायाः स्पर्शमात्रेण सर्वाणि पापानि नश्यन्ति इति अस्माकं विश्वासः तथा सति यदा सः गंगायां गच्छति तदा सः पापी भवितुं नार्हति यः गंगायाम् अस्ति तस्य पापित्वं कथम् इति अनुपपत्तिः गंगायां पापी गच्छति जस्ट लाइक गंगायां घोषः वी हैव अ प्रयोग गंगायां पापी गच्छति अनुपपन्नः प्रयोगः गंगा प्रवाहे यः अस्ति सः पापी भवितुं नार्हति अतः कथं गंगायां पापी गच्छति इति प्रयोगः इति चेत् तत्र वस्तुतः लक्षणा स्वीक्रियते किम् इति भूतपूर्व पापावच्छिन्न लक्षकत्वे पापी पापम् अस्य अस्ति इति पापी इति न पापम् अस्य आसीत् इति भूतपूर्व पापावच्छिन्नत्वं सः पूर्वं पापानि कृतवान्
किन्तु अधुना गङ्गायाः स्पर्शेन तत्र तस्य पापानि नष्टानि इति भूतपूर्वपापावच्छिन्ने लक्षणा इति पापी इति पदस्य भूतपूर्वपापावच्छिन्नः इति लक्षणा स्वीक्रियते। अनुपपत्तिपरिहारार्थं पापी इत्यस्य पूर्वं यः पापं कृतवान् तादृशः इति लक्षणा अस्माभिः स्वीक्रियते, तदा अनुपपत्तिः परिह्रियते। एतत्तु तात्पर्यं। सो तात्पर्यम् आधृत्यैव एतादृशी लक्षणा। यतोहि तत्र सः पापी आसीत्, किन्तु तस्यापि गङ्गायाः स्पर्शमात्रेण पापानि नष्टानि इति कथनमेव तात्पर्यं तत्र। अतः किन्तु यदि तात्पर्य अनुपपत्तिः लक्षणाबीजम् इति न स्वीक्रियते, केवलम् अन्वय अनुपपत्तिपरिहारः करणीयः, तर्हि गङ्गापदस्य नरके लक्षणापत्तेः। Instead of taking lakshana on papi, we can as well take a lakshana on Ganga. यथा तत्र गङ्गापदस्य गङ्गातीरम् इत्यर्थः कृतः, गङ्गायां घोषः इत्यत्र, तथा अत्र गङ्गापदस्य नरके कथं लक्षणा. So this is all superficial argument. यतोहि गङ्गापदस्य तीरे सामीप्यसम्बन्धेन लक्षणा क्रियते, नरके कथं लक्षणा कर्तुं शक्यते? वस्तुतः न शक्यते, न क्रियते, यतोहि गङ्गायाः नरकस्य सम्बन्धः नास्ति. It is just an argument which shows that it could be possible. तत् सम्बद्धः अन्यः कश्चित् अर्थः अपि स्वीकर्तुं शक्यते. गङ्गायां पापी गच्छति इत्यादौ गङ्गापदस्य नरके लक्षणापत्तेः। अत्रापि even then you can take in the तीरे लक्षणा अपि कर्तुं शक्यते किल. गङ्गा तीरे गच्छति, सः गङ्गां न स्पृष्टवान्, अतः सः इतोपि पापी इत्यर्थः अपि स्वीकर्तुं शक्यते। एवं तात्पर्यं यदि न प्रतिसन्धीयते, if you are not paying attention to the तात्पर्य, then you will end up misinterpreting the statements. इत्येव अस्य कथनस्य तात्पर्यं नागेशस्य। गङ्गायां पापी गच्छति इत्यादौ गङ्गापदस्य नरके लक्षणापत्तेश्च। अस्माकं तु, अस्माकं नाम ये तात्पर्य अनुपपत्तिं लक्षणाबीजम् अङ्गीकुर्वन्ति, तेषां भूतपूर्व पापावच्छिन्न लक्षकत्वे तात्पर्यात् न दोषः, तस्य पापनाशः अभूत् इति कथनमेव तात्पर्यम्, अतः न दोषः। नक्षत्रं दृष्ट्वा वाचं विसृजेत् इत्यत्र अन्यः अपि प्रयोगः अस्ति। नक्षत्रं दृष्ट्वा वाचं विसृजेत्। मौनव्रतं कुर्वन्ति केषाञ्चन, तत्र कश्चित् नियमः, नक्षत्रं दृष्ट्वा वाचं विसृजेत्। नक्षत्रं दृष्ट्वा सः पुनः वक्तुं आरभेत इति, अर्थात् पुनः वक्तुं शक्नोति। व्रतकाले नक्षत्रं दृष्ट्वा वाचं विसृजेत् इत्यस्ति। वस्तुतः कः अर्थः? बहिर्गत्वा नक्षत्रं द्रष्टव्यम् इत्यर्थः न। तस्मिन् काले अर्थात् रात्रौ सम्भाषणं कर्तुं शक्यं, न तु प्रातःकाले इति अर्थः। तत्र वस्तुतः नक्षत्रं दृष्ट्वा वाचं विसृजेत् इत्युक्ते साक्षात् नक्षत्रस्य दर्शनानन्तरं सम्भाषणं कर्तुं शक्यते इत्यर्थः प्रतीयते, किन्तु वस्तुतः तात्पर्यं तस्मिन् काले, तद्दिने मेघाच्छन्नः आकाशः, नक्षत्रं न दृश्यते, तर्हि भाषितुं शक्यते वा न वा इति चेत् शक्यते, तस्मिन् काले इत्यर्थः। अत्र अधः व्याख्याने दीयते। कुत्र? It was in the व्याख्यान. Oh, I remember seeing it clearly. I don't find it here now. Okay. So anyway, nakshatram drishtva vacham visrujet इत्यत्र अन्वय संभवे अपि अत्र अन्वयः भवति, अन्वय अनुपपत्तिः नास्ति। नक्षत्रं दृष्ट्वा वाचं विसृजेत् इत्युक्ते अन्वय अनुपपत्तिः नास्ति, तर्हि तथापि लक्षणा स्वीक्रियते इत्यत्र अन्वय संभवे अपि तात्पर्य अनुपपत्त्या एव लक्षणा स्वीकारात्। सो अन्वयः भवति, नक्षत्रदर्शनानन्तरं वाचारम्भणं शक्यं,
अन्वयः सम्भवति तथापि लक्षणा किमर्थं स्वीक्रियते तात्पर्य अनुपपत्तिः नक्षत्रं द्रष्टव्यम् इत्यत्र तात्पर्यं न रात्रिकाले प्रातःकाले सम्भाषणं त्यक्तव्यं मौनम् आचरणीयम् इत्येव तात्पर्यं न तु नक्षत्रदर्शने अतः तात्पर्य अनुपपत्त्या एव लक्षणा स्वीकारात् अतः लक्षणा बीजं किं तात्पर्य अनुपपत्ति प्रतिसंधानम् understanding that there is something that the tatparya is not being conveyed, not that anvaya is not right, that tatparya is not being conveyed. अस्तु तर्हि अन्वयानुपपत्तिः अपि भवतु तात्पर्य अनुपपत्तिरपि भवतु लक्षणाबीजम् उभयम् इति स्वीकुर्मः इति चेत् एक अनुगमकस्वीकारेण निर्वाहे अनेक अनुगमकस्वीकारे गौरवाच्च. So when this tatparya anupapatti can serve as the common factor, anugamaka, that which underlies everything. So when tatparya anupapatti itself can serve as the anugamaka, as the underlying factor for all lakshana, eka anugamaka svikarena nirvahe, aneka anugamaka svikare. तथा सति अन्वयानुपपत्तिरपि तात्पर्यानुपपत्तिरपि इति बहूनाम् अनुगमकानां स्वीकारे गौरवात्. अतः पूर्वमपि दृष्टम् अन्वयादि अनुपपत्तिः तत्र आदिपदेन तात्पर्यं गृह्यते क्वचित् अन्वयानुपपत्तिः क्वचित् तात्पर्यानुपपत्तिः इति चेत् किमर्थं सर्वत्रापि तात्पर्य अनुपपत्त्या एव निर्वाहः कर्तुं शक्यः. अतः लक्षणाबीजं तात्पर्य अनुपपत्ति प्रतिसंधानम् इत्येव वक्तव्यं न तु अन्वयानुपपत्ति प्रतिसंधानम्. स्पष्टम्? अग्रे जहदजहल् लक्षणा विशिष्टार्थबोधकशब्दस्य पदार्थैकदेशे लक्षणायां जहदजहल् लक्षणा इति व्यवहरन्ति वृद्धाः. विशिष्ट अर्थबोधकशब्दस्य सो कश्चित् पदं किञ्चित् विशिष्टम् अर्थं बोधयति तस्य पदार्थ एकदेशे लक्षणायां तस्य पदार्थस्य कस्मिंश्चित् भागे लक्षण पूर्णः पदार्थः न विवक्ष्यते अपि च तस्य पदार्थस्य कश्चन भागः एव विवक्ष्यते. तथा लक्षणायां जहदजहल् लक्षणा जहाति न जहाति कंचन भागं त्यजति कंचन भागं न त्यजति स्वार्थे इत्यर्थः. जहदजहल् लक्षणे इति व्यवहरन्ति वृद्धाः. वाक्यार्थे किंचिदंश त्यागः किंचिदंश परिग्रहश्च. So retaining a part of the shakyartha and omitting the rest, that is jahadajahal lakshana. Atra ग्रामैकदेशे पटैकदेशे च दग्धे ग्रामो दग्धः पटो दग्धः इति व्यवहारः. पटः दग्धः पटः नाम वस्त्रं वस्त्रं दग्धम् इत्युच्यते. कदाचित् अयन् कर्तुं दद्मः तत्र कश्चित् भागः दग्धः तदा अस्माभिः किम् उच्यते वस्त्रं दग्धम् इत्येव व्यवहारः. वस्त्रस्य कश्चन भागः दग्धः इति न व्यवह्रियते. पटो दग्धः एवं ग्रामो दग्धः ग्रामस्य कस्मिंश्चित् भागे दग्धे अपि ग्रामो दग्धः इति व्यवहारः. अत्र ग्रामशब्दे ग्रामैकदेशस्यैव ग्रहणम् एवं पटशब्दे पटस्य एकदेशः एव गृह्यते. अतः जहदजहल् लक्षणा. अत्र ग्रामैकदेशे पटैकदेशे च दग्धे ग्रामो दग्धः पटो दग्धः इति व्यवहारः. तत्त्वमसि इत्यत्र सर्वज्ञत्व अल्पज्ञत्वयोस्त्यागः शुद्धचैतन्ययोरभेदान्वयः. तत्त्वमसि इत्यत्रापि एतादृशी लक्षणा जहदजहल् लक्षणा स्वीक्रियते. कथं तत्र तत्त्वमसि इति प्रसिद्धं महावाक्यं किल औपनिषदं महावाक्यं. तत्र व्याख्यानं पश्यामः. यत्र वाच्यैकदेशत्यागेन एकदेशान्वयः. वाच्यः यः अर्थः तस्य एकदेशः नाम कश्चित् भागः त्यज्यते अन्यः कश्चित् भागः अन्वीयते. तत्र जहदजहदिति. यथा तत्त्वमसि इति तत् त्वम् असि इत्यस्ति. त्वं शब्दस्य तत् शब्दस्य च अभेदः
tatra pratipadyate. So that statement says that tat and tvam are abhinna, both are the same. Tat tvam asi, so you are that. So abheda between tat and tvam. अत्र तत् इत्यनेन किमुच्यते? ब्रह्म उच्यते. त्वम् इत्यनेन जीवः. एवं जीवः एव ब्रह्म. ब्रह्म इति जीवब्रह्मणोः ऐक्यप्रतिपादकं तद्वाक्यं तत्त्वमसि इति. अत्र तत्पदवाच्ये सर्वज्ञत्वादिविशिष्टे त्वं पदवाच्यस्य अन्तःकरणादिविशिष्टस्य अभेद अनुपपत्या. So now when you are saying tatpadena brahma uchyate, tvam padena jivaha, so abhedaha kasmin vishaye. So vadati tat brahma sarvagya, sarvagyam, sarvagya padarthaha, sarvagyatvam asti brahmanaha. जीवात्मनस्तु तत् नास्ति अंतःकरणादि विशिष्टस्य. जीवात्मनः अंतःकरणादि सत्त्वात् सः अल्पज्ञः एव, कदापि सर्वज्ञः भवितुं नार्हति. तर्हि कथम् इति अभेद अनुपपत्तिः, अभेदस्य अनुपपत्तिः. अत्र तत्पदवाच्ये सर्वज्ञत्वादि विशिष्टे त्वं पदवाच्यस्य अंतःकरणादि विशिष्टस्य अभेद अनुपपत्त्या उभयत्र विशेषणांश परित्यागः. तद्विशेषणं यदस्ति, यथा तत् पदस्य सर्वज्ञं चैतन्यम् इत्यादि सर्वज्ञादि विशेषणानि सन्ति. एवं जीवः अपि चैतन्यस्वरूपं, किन्तु तत्र अल्पज्ञत्वादि विशेषणानि सन्ति. विशेषणांशाः त्यज्यन्ते. उभयत्र विशेषणांश परित्यागः. तथा च तत्पदलक्ष्यस्य शुद्धस्य त्वं पदलक्ष्येण सह अभेदान्वय उपपत्तिः. शुद्धं यत् चैतन्यं तस्यैव अभेदः प्रतिपद्यते. तस्य विशेषणानां तु अभेदः उभयत्र सत्वं न प्रतिपाद्यते इत्यर्थः. तथा च तत्पदलक्ष्यस्य शुद्धस्य त्वं पदलक्ष्येण सह अभेदान्वय उपपत्तिः इति अभिप्रायः. इदमुदाहरणं जीवब्रह्मणोरैक्यं ब्रुवतां ब्रह्मवादिनां सिद्धान्त अभिप्रायेण. So obviously this is through Advaita Vedanta, because Tattvamasi is interpreted differently in different philosophies. Yatra abhedah athava aikyam pratipadyate tatrapi lakshyarthah swikaraniyah na tu sakshat वाच्यार्थः. यतोहि वाच्यार्थस्य पूर्णस्य वाच्यार्थस्य अन्वयः न भवति. तत्त्वमसि इत्यत्र सर्वज्ञत्व अल्पज्ञत्वयोस्त्यागः शुद्धचैतन्ययोः. ब्रह्म अपि शुद्धं चैतन्यं, जीवः अपि तथा. अतः शुद्धचैतन्ययोः अभेद अन्वयः. अत्र विशेषणांश परित्यागः. अतः जहदजहल् लक्षण. तत् पदे सर्वज्ञत्वरूपः एकदेशः त्यज्यते, शुद्धचैतन्यमात्रं स्वीक्रियते. एवं त्वं पदे अल्पज्ञत्वरूपः विशेषणभागः त्यज्यते, शुद्धचैतन्यमात्रं स्वीक्रियते. तयोः अभेदः इति वाक्यस्य अर्थः. जहदजहल् लक्षण. Clear with this portion? अस्तु. अग्रे स्वबोध्यसम्बन्धो लक्षणेति केचित्. पूर्वं किमुक्तं लक्षणायाः? स्वशक्यसम्बन्धः लक्षण इति उक्तं. पदमस्ति, स्वपदेन स्वशब्देन पदम् उच्यते. तस्य शक्यः यः अर्थः तत्सम्बन्धः लक्षण इति केचन वदन्ति. इति लक्षणा उक्ता, किन्तु अत्र उच्यते स्वबोध्यसम्बन्धः लक्षण इति केचित्. मीमांसकाः वदन्ति स्वबोध्यसम्बन्धः लक्षण. So idam vakyalakshanayaः udaharanam. So Mimamsakas, they accept lakshana not only in pada but in the vakya. Swam vakyam
तेन बोध्यः ज्ञाप्यः तेन वाक्यस्य लक्षणा. So they take lakshana in the sentence as a whole and not in words. किमर्थं गभीरायां नद्यां घोषः इत्यादि अनुरोधात्. क्वचित् यथा गंगायां घोषः तथा गभीरायां नद्यां घोषः इति कश्चित् प्रयोगः. So a ghosha, a village in a deep river. Nadi gabhira. Gabhira means depth. So in a river which is very deep. Atrapi saiva anupapattihi. Because nadyam tu ghoshaha na sambhavati iti. किन्तु अत्र लक्ष्यार्थः कथं स्वीकरणीयः कस्य पदस्य लक्षणा गभीरा इति पदस्य लक्षणा वा नदी पदस्य लक्षणा वा गभीरायां नद्यां घोषः इत्यादि अनुरोधात् तथा हि न तावद् गभीरपदं तीरलक्षकम् अस्तु गभीरपदस्य तीरे लक्षणा इति स्वीकुर्मः अर्थात् गभीरपदस्य लक्ष्यार्थः तीरम् तदा किं भवति तीरे नद्यां घोषः इति वाक्यं भवति. If you are saying the गभीर पद means तीर गभीर पदस्य तीरे लक्षणा यदि स्वीक्रियते तर्हि गभीर पदस्य तीरम् इत्यर्थः तीरे नद्यां घोषः इति वाक्यम् अन्वयः न भवति. न तावत् गभीर पदं तीरलक्षकं नद्याम् इति अनन्वयापत्तेः. सो तीरे नद्याम् इति परस्परं समानाधिकरण्येन अन्वयः न भवति. नहि तीरम नदी. सो तीर इज नॉट नदी अतः यत्र समान विभक्तिः तत्र समानाधिकरण्यम्. गभीरा शब्देन यः पदार्थः नदी शब्देन यः पदार्थः उभौ अपि समानौ समानाधिकरण्यम् अस्त्येव. गभीरा पदेनापि नदी एव उच्यते नदी इत्यनेनापि नदी एव उच्यते तत्र समानाधिकरण्यम्. यत्र तु तीरे नद्यां घोषः इत्युक्ते तीरे अस्ति वा नद्याम् अस्ति वा वैयधिकरण्ये प्रयोगः न सम्भवति. न हि तीरं नदी अत एव न नदीपदेपे नदीपदेपि. अस्तु तर्हि नदी इत्यस्य नदीतीरम् इति लक्षणां स्वीकुर्मः तदा किं भवति गभीरायाम् अथवा गभीरे नदीतीरे घोषः. So gabhira there the depth does not refer to tira. Tira is not gabhira. Atayeva na nadi padepi gabhira padartha ananmayat. So gabhire tire ghoshaha ityapi na bhavati because the tira is not gabhira. It is the nadi which is deep, not the tira. Evam cha gabhira pade api lakshyarthah svikartum na shakyate. Nadyam api na svikartum shakyate. Natavad gabhira padam tira lakshakam नद्याम इति अनन्वयापत्तेः. न हि तीरं नदी अतएव न नदी पदेपि गभीर पदार्थ अनन्वयात् न हि तीरं गभीरम् न च प्रत्येकं पदद्वये सा. अस्तु तर्हि गभीर पदस्यापि तीरे लक्षणा नदी पदार्थस्यापि तीरे नदी पदस्यापि तीरे लक्षणा इति प्रत्येकं स्वीकुर्मः इति चेत् न च प्रत्येकं पदद्वये सा विशिष्ट नदी बोध अनापत्तेः. So what is the तात्पर्य here? घोषा is situated on the bank of a very deep river. अतः गभीरत्व विशिष्टायाः नद्याः तीरे घोषः इत्यर्थः विवक्षणीयः. किन्तु यदि प्रत्येकं लक्षण गभीरपदेनापि तीरं बोध्यते नदीपदेनापि तीरं बोध्यते तर्हि तीरे घोषः इत्यर्थः भवति. गभीरायाः नद्याः तीरे घोषः इत्यर्थः न बुध्यते. न च प्रत्येकं पदद्वये सा विशिष्ट नदीबोध अनापत्तेः. तस्मात् समुदाय बोध्य गभीरत्व विशिष्ट नदी पदार्थः तत्संबंधः लक्षणा. अतः किं क्रियते गभीरायां नद्याम् इति पदसमुदायः वाक्यमस्ति तस्य कः अर्थः गभीरत्व विशिष्टा नदी इति बोध्यः अर्थः. So the वाक्य we are not looking at the level of the pada, we are looking at the level of the वाक्य. तस्य वाक्यस्य गभीरत्व विशिष्ट नदी इत्यर्थः. अस्य पदार्थस्य तत्संबद्धः गभीरत्व विशिष्ट नद्या संबद्धः तीरपदार्थः तस्मिन् लक्षणा. अतः स्वबोध्य संबंधः. स्वं नाम वाक्यं समुदायः पदसमुदायः तेन बोध्यः अर्थः गभीरत्व विशिष्ट नदी पदार्थः तत्संबंधः लक्षणा इति स्वबोध्य संबंधो लक्षणा इति मीमांसकाः वदन्ति.
अतः वाक्ये अपि लक्षणा भवति न केवलं पदे. So lakshana is not limited to vakya, it can also be at the level of the pada. अन्या काचित् लक्षणा अत्र उच्यते द्विरेफपदस्य. द्विरेफः इत्यस्ति. कः अर्थः? Any of you know what is द्विरेफ? Namaste, it is Brahmara. Brahmara, it is a bee. Dvirepa means a bee. How do we get it? Is dvau rephau, two rephas. Brahmara iti pade bhakarottaraha kaschid rephah evam ante ekah rephah asti dvirepa yatra dvau rephau nama bhramaraha iti dvirepa padena bhramaraha bee uchyate. कथमत्र इति प्रश्नः. द्विरेफपदस्य स्वलक्ष्य भ्रमर शब्दवाच्यार्थे. So द्विरेफ is not a bee, that is the padartha. सः वस्तुतः यः भ्रमर पदार्थः, that insect does not have two rephas. Right? The two rephas are present in a word which represents that insect. There is a difference. You cannot say dvau rephau yasya saha dvirepha. Dvirefa means a word. It is not a padartha. It cannot refer to the padartha bee, because that bee does not have two rephas. It is a word which represents the bee, which is Bhramara, which has two rephas. Ataha sakshat dvirepa padaha, even though it sounds like yaugika. Dvau rephau yasya dvirepaha, it is not yaugika, because when we say a yaugika pada, like pakang karoti, it is a padartha, the pachaka, the cook, who actually does the paka. So the yaugika, the meaning directly refers to the padartha and not to another pada. Okay, so wherever we are taking yaugika, the artha which we derive from the avayavas, it is the meaning which applies to the padartha, not to the pada. Atayeva saha yogaha shaktihi, because it is directly a sambandha between pada and padartha. But in this case, dvirefa means a word, and that word has a different meaning. So now we are saying dvirefa refers to the meaning. So there is an in-between link. Dvirefa padasya swalakshya bhramara shabda vacyarthe lakshanaya. Now dvirefa means a bee. Bhramara means the word bhramara. Bhramara shabdasya yaha vacyarthaha bhramara padarthaha tatra lakshana. Tatra lakshita lakshana iti vyavaharaha. So we are taking lakshana at two stages. In the first stage, the word dvirepa refers to bhramara by lakshana, to the word bhramara by lakshana. The word bhramara refers to the bhramara padartha. Okay, so there are two steps. The word dvirepa referring to the bhramara padartha is called lakshita lakshana. द्विरेफपदस्य स्वलक्ष्य भ्रमर शब्द वाच्यार्थे लक्षणायां लक्षित लक्षणा इति व्यवहारः. स्वबोध्य पदवाच्यत्वं सम्बन्धः. So what is the sambandha here? स्वं नाम द्विरेफपदं, तेन बोध्यं पदं भ्रमरपदं, भ्रमरपदेन वाच्यः भ्रमरपदार्थः. स्वबोध्य पदवाच्यत्वं सम्बन्धः. So when this word refers to a different word, that word refers to a padartha. So now we are saying this word directly refers to that padartha. It is called lakshita lakshana. Dvirepa padasya swalakshya bhramara shabda vacyarthe lakshanayam lakshita lakshana iti vyavaharaha. Swabodhya padavacyatvam sambandhaha. This is actually not accepted by many. So they say vastutaha rudhihi. Dvirepa shabdasya atrapi vyakhyaane kutrachidasti. Rudhya eva etat. We actually accept Shakti and not Lakshana, but according to Tarkikas, there is Lakshita Lakshana in this case. Okay, so evam Lakshanayaha आदौ गौणी शुद्धा इति भेदः प्रतिपादितः. ततः जहल्लक्षणा अजहल्लक्षणा जहदजहल्लक्षणा इति. ततः तात्स्थ्यादि निमित्तानि प्रतिपादितानि. अन्वय अनुपपत्ति प्रतिसंधानम अथवा तात्पर्य अनुपपत्ति प्रतिसंधानम लक्षणा बीजम इति प्रतिपादितम्. अत्र इदानीं लक्षित लक्षणा प्रकारान्तरेण पुनः लक्षणा द्विविधा.
इदानीम् अन्यः कश्चित् विभागः प्रदर्श्यते लक्षणायाः. So the different vibhagas are based on different factors. Okay, so the first vibhaga, which is Gauni and Shuddha, it represents the sambandha. What kind of sambandha exists between Vachyartha and Lakshyartha. Whereas the Jahatsvartha, Ajahatsvartha, Jahad-Ajahatsvartha, it refers to the kind of the Shakyartha, to what extent the Shakyartha is a part of Lakshyartha. So in Jahatsvartha it is not at all a part. In Ajahatsvartha its meaning is expanded, whereas in Jahad-Ajahal Lakshana its meaning is contracted. Ityevam Shakyarthasya Lakshyarthasya katham किं शक्यार्थस्य लक्ष्यार्थे भानं भवति वा न वा इति दृष्ट्या सः विभागः कृतः. इदानीम् अन्यप्रकारेण विभागः क्रियते. प्रकारान्तरेण पुनर्लक्षणा द्विविधा तथा हि प्रयोजनवती रूढा लक्षणा द्विविधा मता इति. असति प्रयोजने शक्यसम्बन्धः निरूढलक्षणा. प्रयोजनवती and रूढा. So लक्षणायाः द्वैविध्यम्. यत्र लक्षणया किञ्चित् प्रयोजनं साध्यते. So why do you represent when you can say गङ्गातीरे घोषः? किमर्थं गङ्गायां घोषः इत्युच्यते? तत्र किञ्चित् प्रयोजनम् अस्ति. So there is a purpose, specific purpose for which you are using lakshana. So such cases we call it prayojanavati. Whereas in some cases there is no specific prayojana for using a pada to represent a lakshyartha. सा लक्षणा रूढा इत्युच्यते. रूढा अथवा निरूढा. असति प्रयोजने शक्यसम्बन्धः निरूढलक्षणा. तत्र किमपि प्रयोजनं नास्ति. So why not say the lakshya, I mean lakshya can be represented by a different pada. किमर्थम् अनेन पदेन उच्यते इत्यत्र किमपि प्रयोजनं न भवति. असति प्रयोजने शक्यसम्बन्धः निरूढलक्षणा. त्वचा ज्ञातम् इत्यादौ. त्वचा ज्ञातम्, त्वक् नाम the skin. So he knows through his skin. शैत्यं वा उष्ण्यं वा त्वचा ज्ञातम् इति. इत्यादौ यथा त्वचः त्वगिन्द्रिये. अत्र त्वक् शब्दस्य त्वगिन्द्रिये लक्षणा. So tvak refers to the skin, that is the physical organ which covers the body. But the tvagindriya is actually the sense receptors. Okay, those which can perceive touch. Those are the tvagindriya. You cannot know through just the skin. Okay, if it is just the skin devoid of its receptors, you cannot know. So it cannot be a karana for jnana. Tvacha jnatam ityatra त्वक् करणकं ज्ञानम् इति भवति. केवलस्याः त्वचः ज्ञाने करणत्वं नास्ति. इन्द्रियस्यैव अस्ति. So it is only the indriya which can perceive knowledge, which can be the karana for knowledge, not the physical organ. अतः त्वचा ज्ञातम् इत्यादौ त्वचः त्वगिन्द्रिये लक्षणा. So the word त्वक् does not mean the physical skin. त्वगिन्द्रिये त्वचि तात्स्थ्य तात्स्थ्येन त्वगिन्द्रिये लक्ष्यणा इति स्वीक्रियते. किं प्रयोजनं वैसे त्वचा त्वगिन्द्रियेण ज्ञातम् इत्येव वक्तुं शक्यते. There is no specific prayojana in saying त्वचा ज्ञातम्. तत्र तु निरूढा लक्षणा. So सर्वत्र तत्र त्वक् शब्देन त्वगिन्द्रियं लक्ष्यते इत्येव उच्यते. इयं तु शक्त्यपरपर्यायैव. This is as good as shakti. त्वच् शब्दस्य त्वगिन्द्रियम् इत्यर्थः. So in some cases it could mean the skin, the physical organ. In some cases it could mean the sense receptor. Iyam tu shaktyaparaparyayaiva. The nirudha lakshana is as good as shakti. Gangayam ghoshaha ityatra tire gangagata shaitya pavanatwadi pratitihi prayojanam. So गंगायां घोषः इत्यत्र तु लक्षणायां प्रयोजनम् अस्ति. किं प्रयोजनं? तीरे गंगायाः तीरं तीरे गंगागत शैत्य पावनत्वादि प्रतीतिः. So by saying गंगायां घोषः, we are transporting the dharmas of Ganga such as shaitya or pavanatva to the tira and thereby to the grama. So that ghosha has these properties. Ityarthah. Gangayam ghoshaha ityatra tire
गंगागत शैत्य पावनत्वादि प्रतीतिः प्रयोजनम् गौर्वाहीकः इत्यत्र सादृश्यं लक्ष्यतावच्छेदकं गवाभेद प्रत्ययः प्रयोजनम्. So there also we are trying to there is a similarity between the go and vahika or agnirmanavakah. अतः तत्र सादृश्य प्रतिपादनम् अभेद प्रत्ययः प्रयोजनम्. कुन्ताः प्रविशन्ति इति भीतिपलायमान वाक्ये. So कुन्ताः प्रविशन्ति, so the spears are coming इति केन उच्यते? भीतिपलायमान वाक्ये. Somebody who is running away, say thieves or a thief runs away on seeing the policeman. He says, oh, guns are here. So he refers to the guns because he is scared of the gun and not of the policemen themselves. एवं कुन्ताः प्रविशन्ति इति भीतिपलायमानवाक्ये कुन्तविशिष्टपुरुषे. सो लक्ष्यार्थः कुन्तविशिष्टपुरुषः. किं प्रयोजनं? कुन्तगततैक्ष्ण्यप्रतीतिः. The kunta as an ayudha, it is very sharp and piercing. तद्गतस्य तैक्ष्ण्यस्य प्रतीतिः लक्ष्यार्थे अपि भवति इति प्रयोजनम् इत्याहुः. So all these prayogas, lakshana, are made with a purpose. So the purpose is to impose some attribute of the shakyartha to the lakshyartha. Okay, so not directly expressing the lakshyartha. So you are taking it through lakshana is because it will convey a particular meaning which would not be conveyed if that meaning is directly said, expressed. Okay, so ataha prayena prayojanavati lakshana कदाचित् निरूढ़ा लक्षणा अपि भवति इति प्रयोजनवती रूढ़ा लक्षणा द्विविधा मता इति इत्याहुः. के आहुः? If you remember the beginning of the लक्षणा, ननु लक्षणा कः पदार्थ इति चेत् अत्र तार्किकाः इत्याहुः. So everything which he represented now in the Paramalaghu Manjusha is all lakshana according to the Tarkikas. Nyaya Shastra matena iyam lakshana iti Tarkikaha ahuhu iti anvayaha. Tarkikaha lakshanam evam vadanti. So all the types of lakshana, the different examples, everything was according to the Tarkikas. Sarva muktva तन्न एतत् सर्वं न अङ्गीकुर्मः वैयाकरणमते लक्षणा नास्ति इति नागेशस्य सिद्धान्तः. सति तात्पर्ये सर्वे सर्वार्थवाचकाः इति भाष्यात् लक्षणायाः अभावात्. सो परमलघुमञ्जूषायां उक्तप्रकारेण वैयाकरणमते लक्षणा एव नास्ति. सो वी डू नाट् एक्सेप्ट् अ सेपरेट् वृत्ति काल्ड् लक्षणा. अत्र तु वस्तुतः शक्तिरेव इति प्रतिपादयति. तन्न सति तात्पर्ये सर्वे सर्वार्थवाचकाः इति भाष्यात्. भाष्ये वाक्यमेकमस्ति, अग्रे उच्यते, कुत्र गतं? सर्वो शब्दः तात्पर्यानुसारं सर्वमर्थम् अभिधत्ते इति भाष्यम् इति भाष्यम्. So words are not, their meanings are not restricted by themselves. Sati tatparye, based on the vivaksha, a word can convey different meanings. It can convey almost all possible meanings. इत्येव भाष्यकारेण उच्यते. अतः सर्वे सर्वार्थवाचकाः इति भाष्यात् लक्षणायाः अभावात्. So this सर्वे सर्वार्थवाचकाः is something which is often used in Vaiyakarana parlance. Okay. Kvadachit dhatunam anekarthatvam, even though the dhatus meanings are indicated in the dhatu patha, there are many cases where we see that the dhatus are used in a wide range of meanings. Okay, not in that particular sense. Atah tatrapi sarve sarvarthavachakaha iti asmabhihi prayujyate. It basically means that artha cannot be restricted. Asya padasya ayameva arthaha iti pratignyaya vaktum na shakyate. So it depends on what is the tatparya, what is the intention ityarthaha. सति तात्पर्ये सर्वे सर्वार्थवाचकाः इति भाष्यात् लक्षणायाः अभावात्. वृत्तिद्वयावच्छेदककल्पने गौरवात्. If we accept lakshana vritti also, vrittidvayam asti, because lakshana is rooted in shakti. You cannot have shakti, you cannot have lakshana without shakti. Yatra lakshana tatra shakti bhavet.
you first take shakti, शक्यतावच्छेदकम् अस्ति, शक्यार्थः अस्ति, शक्यार्थस्य अनुपपत्तिः प्रतिसन्धातव्या, अन्वयस्य वा तात्पर्यस्य वा अनुपपत्तिः अस्ति इति विचिन्त्य ततः लक्ष्यतावच्छेदकमूलकं लक्षणा क्रियते. So vrittidvaya, you are taking two vrittis compulsorily because lakshana is not a direct vritti. You cannot directly say that this word means this. Okay. अतः वृत्तिद्वय अवच्छेदकद्वय कल्पने, वृत्तिद्वयं शक्तिः लक्षणा इति वृत्तिद्वयं तद् अवच्छेदकद्वयं, शक्यतावच्छेदकं किञ्चित् लक्ष्यतावच्छेदकं किञ्चित् इति कल्पने गौरवात्. So you are saying to understand Gangayam Ghoshaha, you should first know the Shakyatavachedaka, know the Shakya Padartha, then know the Lakshyatavachedaka and know the Lakshyartha. It is all too big for understanding. You cannot, Jnane Gauravam Bhavati, Jaghanya Vritti Kalpanayaha Anyayatvacha. Also, Atra Kim Kriyate Ado Shaktihi Svikriyate Tyajyate Anantaram Lakshana Svikriyate. तर्हि किमर्थं मध्ये शक्तिः भवेत्? जघन्यवृत्तिः, जघन्यं नाम त्याज्यं. सो एकं वस्तु केवलं त्यागार्थं कस्यचन वस्तोः स्वीकरणं अन्याय्यं, जघन्यवृत्तिकल्पनायाः अन्याय्यत्वाच्च. अतः अत्र केवल त्यागार्थं शक्तेः स्वीकारे अन्याय्यत्वं. वृत्तिद्वयस्य अवच्छेदकद्वयकल्पने गौरवं, जघन्यवृत्तिकल्पनायाः अन्याय्यत्वं च. कथं तर्हि गंगादिपदात् तीरप्रत्ययः? अस्तु, एतत् लॉजिकली अस्तु, शक्तिद्वयं गौरवं वृत्तिद्वयं गौरवम् इत्यादि, किन्तु अनुभवसिद्धमस्ति गंगायां घोषः इत्यत्र गन्धकापदात् तीरप्रतीतिः. कथम् इति चेत् कथं तर्हि गंगादिपदात् तीरप्रत्ययः? भ्रान्तोऽसि सति तात्पर्ये सर्वे सर्वार्थवाचकाः इति भाष्यमेव गृहाण. So he says the bhashya itself is pramana that the word Ganga itself can convey the meaning of tira. Ganga padat shaktya eva tirasya bhanam natu lakshana iti prathak vrittihi tatra kalpaniya. Tathahi shaktihi dvividha prasiddha aprasiddha cha. So Shakti is of two kinds. One is the Prasiddha Shaktihi, Apara Aprasiddha Shaktihi. आ मंदबुद्धि वेद्यात्वं प्रसिद्धात्वं. प्रसिद्धा नाम का? मंदबुद्धीनामपि अनुभव वेद्या. सो ये मंदबुद्धयः ते अपि गंगापदात् गंगाप्रवाह रूपम् अर्थम् अवगन्तुं शक्नुवन्ति. अतः गंगापदस्य प्रवाहे प्रसिद्धा शक्तिः. सहृदय हृदय मात्र वेद्यात्वं अप्रसिद्धात्वं. किन्तु यः अर्थः सहृदय हृदय मात्र वेद्यः, only those who are sahridayas can understand Gangayang Ghoshaha. It is true, Gangayang Ghoshaha, unless somebody explains it, if for you to understand by yourself, there requires to be some qualification, what they call as a sahridaya. Yaha uktasya tatparyam ग्रहीतुं शक्नोति. सहृदय हृदय मात्र वेद्यात्वम् अप्रसिद्धात्वम्. अतः गंगायां घोषः इत्युक्ते मंदबुद्धयः गंगापदात् तीरं ज्ञातुं न प्रभवन्ति. ये तु सहृदयाः ते हृदयेन तादृशमर्थम् अवगच्छन्ति. अतः शक्तिर्द्विविधा, प्रसिद्धा अप्रसिद्धा च. आमन्दबुद्धिवेद्यात्वं प्रसिद्धात्वं, सहृदय हृदय मात्र वेद्यात्वम् अप्रसिद्धात्वं. तत्र गंगादिपदानां प्रवाहादौ प्रसिद्धा शक्तिः. सो या शक्तिः गंगापदेन तीर प्रवाहस्य प्रतीतौ प्रसिद्धा शक्तिः, तीरादौ च अप्रसिद्धा. गंगापदेनैव तीरस्यापि प्रतीतिः भवति, किन्तु सा अप्रसिद्धा शक्तिः. सो बेस्ड ऑन योर आउटलुक, बेस्ड ऑन द training, if you are a sahridaya, you will be able to understand that shakti, but that is also shaktireva. Tatra prithak वृत्तिः नास्ति. साक्षात् गंगापदेन तीरस्य प्रतीतिः. तत्र किं बीजम्? अत्र तीरमेव बुध्यते इत्यत्र तात्पर्यमेव प्रमाणम्. अत एव सति तात्पर्ये सर्वे सर्वार्थवाचकाः इति भाष्यमेव गृहाण. ननु सर्वे सर्वार्थवाचकाः इति चेत् ब्रूषे. वयम् एतत् स्वीकुर्मः, सर्वे सर्वार्थवाचकाः इति स्वीकुर्मः चेत् तर्हि घटपदात् पटप्रत्ययः किं न स्यात्? So it is
non-regulative. So you can say anything and mean anything. So घटः इत्युच्यते वस्तुतः पटः विवक्ष्यते इति कुतो न भवति. घटपदात् पटप्रत्ययः किं न स्यात् इति चेत् न. सति तात्पर्ये इत्युक्तत्वात् तात्पर्याभावात् इति गृहाण. So the conditioning factor is the tatparya. So that is why even in Lakshana he said it is the tatparya which governs what is the Lakshana. So it is basically the intention, what is being conveyed. So घटपदात् घटपदस्य पटार्थे तात्पर्यं नास्ति इत्यनेनैव सा प्रतीतिः न भवति. यत्र तात्पर्यम् अस्ति गङ्गापदस्य तीरे गङ्गापदेन तीरं बुध्यताम् इति तात्पर्यं यत्र अस्ति तत्र तादृशस्य अर्थस्य भानं भवति. तात्पर्यं च अत्र ऐश्वरम्. अस्तु, कस्य तात्पर्यं? हूज इंटेंशन? तात्पर्यं च अत्र ऐश्वरम्. यथा ईश्वरेच्छा शक्तिः इति तार्किकैरुच्यते, अत्र ईश्वरस्य तात्पर्यं देवता महर्षि लोक वृद्ध परम्परातः अस्मदादिभिः लब्धम्. सो तत् तात्पर्यं वयं जानीमः कथं. देवता महर्षि लोक वृद्ध परम्परातः. So through the gods or the sages or the वृद्ध परम्परा. So our lineage. एवं परम्परया एतत् तात्पर्यम् अस्माभिः अस्मदादिभिः लब्धम् इति सर्वं सुरूढम्. इत्येवं परमलघुमञ्जूषायां लक्षणा प्रकरणे लक्षणा प्रत्याख्यायते अथवा निराक्रियते. अर्थात् लक्षणा इति पृथक् वृत्तिः नास्ति इति सिद्धान्तः अत्र. लक्षणा इति व्यवहारः क्रियते किन्तु वस्तुतः सा अप्रसिद्धा शक्तिः. All the udaharanas are correct. You are not negating the udaharanas. तैः उदाहरणैः तादृशः अर्थः बुध्यते इति सर्वं सत्यं. He is just negating that Lakshana is not a separate vritti. It is not different from Shakti. Okay? It is a kind of Shakti which is not prasiddha. सामान्यतः तस्य अर्थस्य प्रतीतिः न भवति. प्रसङ्गवशात् तात्पर्यानुरोधेन तादृशस्य अप्रसिद्धायाः अपि शक्तेः प्रतीतिः भवति इति नागेशस्य मतम्. Any questions? So अद्य कृतं संक्षेपेण पुनः पश्यामः. अन्वय अनुपपत्ति प्रतिसन्धानं लक्षणाबीजम् इति तार्किकाः वदन्ति. वस्तुतः तात्पर्य अनुपपत्ति प्रतिसन्धानमेव बीजम्. तात्पर्याधारेणैव लक्षणा क्रियते न तु केवलम् अन्वयाधारेण. अत एव गङ्गायां घोषः इत्यत्र गङ्गापदस्यैव तीरे लक्षणा न तु घोषपदस्य मकरादिषु लक्षणा. अत एव गङ्गायां पापी गच्छति इत्यत्र पापी इत्यस्य भूतपूर्वपापावच्छिन्ने लक्षणा न तु गङ्गापदस्य नरके लक्षणा इत्यादि प्रतिपादितम्. स्वबोध्यसम्बन्धः लक्षणा नाम वाक्यलक्षणा विषये दृष्टवन्तः. गभीरायां नद्यां घोषः इत्यत्र केवलस्य गभीरपदस्य वा केवलस्य नदीपदस्य वा लक्षणा न अपि तु गभीरत्वविशिष्टा या नदी तस्याः तीरे लक्षणा. एवं स्वबोध्यसम्बन्धः लक्षणा सा एव वाक्यलक्षणा इत्युच्यते. लक्षितलक्षणा अपि दृष्टा. द्विरेफपदात् भ्रमरपदं बोध्यते. तस्य वाच्यः अर्थः भ्रमरपदार्थः. द्विरेफपदस्य भ्रमरपदार्थे लक्षितलक्षणा इति वदन्ति. पुनः द्वैविध्यं दृष्टं. प्रयोजनवती रूढा. यत्र किञ्चित् प्रयोजनं भवति यथा तीरे शैत्यपावनत्वादिप्रतीतिः प्रयोजनं सा प्रयोजनवती लक्षणा. अन्या रूढा अथवा निरूढा लक्षणा इत्युच्यते. एतत् सर्वम् उक्त्वा वैयाकरणमतानुगुणं लक्षणायाः निराकरणं दृष्टम्. सति तात्पर्ये सर्वे सर्वार्थवाचकाः इति भाष्याश्रयेण यत्र तात्पर्यमस्ति तत्र काचिद् अप्रसिद्धा शक्तिः भवति. शक्तिद्वयकल्पने गौरवं जघन्यवृत्तिकल्पने अन्याय्यम्. एकां वृत्तिं स्वीकृत्य त्यजामः इत्येतत् अन्याय्यम् इति कारणेन शक्तिः द्विविधा प्रसिद्धा अप्रसिद्धा. आमन्दबुद्धिवेद्यात्वं प्रसिद्धात्वं सहृदयहृदयमात्रवेद्यात्वम् अप्रसिद्धात्वम्. अतः गङ्गापदात् गङ्गापदस्य प्रवाहे प्रसिद्धा शक्तिः तीरादौ तु अप्रसिद्धा शक्तिः. तात्पर्यानुगुणं सा शक्तिः बुध्यते. तात्पर्यं च ईश्वरं
देवता महर्षिलोक वृद्धपरम्परातः अस्मदादिभिर्लब्धम् इति लक्षणाप्रकरणं समाप्तम्. Any questions? So in the next class we will talk about Vyanjana. Okay, so there are three vrittis: Shakti, Lakshana and Vyanjana. Tarkikas take Shakti, Lakshana. They say Vyanjana is not required. Vyakaranas, I mean Nagesha says Shakti and Vyanjana are required, but Lakshana is not required. Okay, so we will see that in the next class. Shivannatva hi Nageshe Nanindya Paramalaghu Vyakarana Siddhanta Manjosha Isha Virachyate. So the next class is on next Wednesday. Okay, so no class on Friday or Monday. Okay, so the next class for Manjusha will be on next Wednesday. Dhanyawadaha.